नमः संस्कृताय। साथियों, स्वागत है आप सबका सरल संस्कृत संभाषण इस यूट्यूब चैनल पे। संप्रति संस्कृत वार्ताः श्रूयन्ताम्। नूतन लोकसभाया अधिवेशनं नवदेहले सोमवासरतः अष्टादशतम्याः लोकसभायाः आद्यम अधिवेशनं समारब्धम्। अस्मिन् समये निर्वाचित सदस्यानां प्रमाण स्वीकरणं जून 26 दिनांके बुधवासरे नूतन सभापतेश्च चयनं भविष्यति। जून 27 दिनांके राष्ट्रपतेः द्रौपदी मुर्मुवर्या उभय सदनम् उद्दिश्य भाषणं करिष्यति। तत्कालीन सभापतेः भर्तृहरि मह्यव नियुक्त विषये विपक्षैः संघर्षाध्यता वर्तते। विपक्ष सदस्याः तात्कालिकं सभापतिं बहिष्कुर्युः। जून 28 दिनांके राष्ट्रपतेः भाषणस्य उपरि चर्चा आरप्स्यते। जुलै 2 तृतीये दिनांके वा प्रधानिनो भाषणस्य साध्यता वर्तते। श्रोतारः अग्रे सरामः। शुण्डिक्रयणे महिलाधिक्यं जेरुसले इस्रेल। गतवर्षे अक्टोबर 7 दिनांके इस्रेलोपरि हमास गणेन कृताक्रमणात् असुरक्षता भावना महिलाः बाधमाना बाधमाना वर्तते। अतः आत्मरक्षणाय भूषुण्डीः प्राप्तुम् इच्छुकानां इस्रेली महिलानां संख्या वर्धमाना अस्ति। एतावत्पर्यन्तं 42,000 भूषुण्डी अनुमतये आवेदनाः प्रादुः। 18,000 महिलाभ्यः भूषुण्डी प्राप्तुम् अनुमतिः प्रदत्ता इति भद्रता सचिवालयो असूचयत्। संख्येयं युद्धपूर्वं प्राप्त भूषुण्डिकानाम् अपेक्षया त्रिगुणिता वर्तते। इस्रेल आक्रांत पश्चिमतीरे च सद्यः 15,000 महिलाः भूषुण्डीयुक्ता वर्तन्ते। 10,000 महिलाः भूषुण्डी चालन प्रशिक्षणाय स्वनाम्नां पञ्जीकरणम् अकुर्वन्। गाजायाः दक्षिण रफा नगरस्य बाह्यवलये निराश्रितकेन्द्रोपरि इस्रेल सैन्यं कोशाक्रमणम् अकरोत्। तत्र 25 जनाः मृता भूत्वा 50 जनाः व्रणिताः इति गाजा आरोग्याधिकारिणः त्वराक्षणा कार्यकर्तारः असूचयन्। श्रोतारः अग्रे सरामः। ज्येष्ठ साहित्यिकारा अस्तंगता बेंगलुरु कन्नड़ साहित्य क्षेत्रस्य अपरं नक्षत्रम् अस्तंगतं ज्येष्ठा लेखिका नाडोज कमला हंपना शनिवासरे हृदयाघातेन पुत्रीगृहे निधनम् अवाप। वयोसहज आरोग्य समस्याभिः बाधिता इयं पतिं डॉक्टर पंडित नागराजय्यं पुत्रीद्वयं पुत्रं बन्धून् च विहाय परलोकम् अगच्छत्। मुख्यमंत्री सिद्धरामय्येन सह नैके गण्याः अन्तिमदर्शनम् अलभन्त। कमलाहंपनायाः अपेक्षानुगुणं देहं MS रामय्य वैद्यकीय महाविद्यानिलयाय दानं कृतम्। बेंगलुरु मध्ये उपन्यासिका प्राचार्या च भूत्वा कन्नड़ जैन साहित्ये विशेषाध्ययनम् अकरोत्। नैकाभिः प्रशस्तिभिः पुरस्कृतेयं मूडबिद्रे मध्ये प्रवृत्ते अखिल भारत कन्नड़ साहित्य सम्मेलने सर्वाध्यक्षा आसीत्। श्रोतारः प्रिय श्रोतारः बन्धवस्य अग्रे पठामः शृणुमः। निर्माणे एव तृतीय सेतु पतनं चंपारण बिहार प्रान्तस्य चंपारण मंडलस्य मोतिहारी मध्ये निर्माण स्तरे वर्तमान सेतुः भानुवासरे प्रापतत। राज्ये एषा तृतीया घटना। कापि जीवहानि न अभवत् इति अधिकारिणो असूचयन्। 26 मीटर उन्नते विद्यमानस्य सेतोः पतनाय कारणं न ज्ञातं। विचारणायै आदेशः कृतः। जून 18-22 दिनाङ्कयोः अररिया मंडले सिवान मंडले च सेतुद्वयस्य पतनम् अभवत्। श्रोतारः अग्रे सरामः। पठामः नूतनं समाचारम्।
पुष्पक परीक्षायां यशः बेंगलुरु क्षिपणि उड्डयन व्ययस्य न्यूनीकरणार्थम् इति इसरो पुनः उपयुज्यमानस्य प्रयोगः चित्रदुर्ग समीपे चल्लकेरे मध्ये यशस्वीरूपेण प्राचलत्। अत्यन्तं कष्टदायक प्रत्याह्वान सन्निवेशे पुष्पक स्वयं चलित भूत्वा अवतरण सामर्थ्यस्य परीक्षा दृष्ट्या प्रयोगायम् आसीत्। प्रयोगोऽयम् आसीत् विमानस्य पक्षयुक्तं पुष्पकवाहकं भारतीय वायुदलस्य चिनो ऊर्ध्वाटिकया भूमितः 4.5 किलोमीटर उपरि नीतम्। ततः धावनपथेन ततः तत् अधः पातितं पुष्पकौ स्वयं चलीभूत्वा स्वमार्गं सम्यक् कृत्वा धावनपथे आगच्छत्। धावनपथस्य केन्द्रपथे निश्चितरूपेण अवतरणे पुष्पकस्य वेगः प्रतिघण्टां 20-30 किलोमीटर आसीत्। यात्रिविमानानाम् अवतरणे तेषां वेगः 60-200 किलोमीटर वर्तते चेत् युद्धविमानानां वेगः प्रतिघण्टां 80-200 किलोमीटर वर्तते। प्रियश्रोतारः बन्धवस्य अग्रेसर अस्सां प्रवाहेण संत्रस्ताः गुवाहाटी अस्सां में प्रवाह परिस्थितिः गभीरा भूत्वा 4,00,000 संत्रस्ता इत्याधिकारिणो असूचयन्। अस्सां राज्यस्य नैकेषु भागेषु वर्षाधारा न्यूना भूत्वा परिस्थितिः श्रान्ता चेदपि 19 मण्डलानि सन्त्रासितानि। प्रवाह भूपतन चण्डमारुतैः राज्ये 37 जनाः मृताः। एकः दृश्यतां गतः। कामरूप तमुलपुर हेमकंडे कामरूप महानगरमण्डले सा 19 मण्डलेषु 3,90,400 एकनवति जनाः बाधिताः। गुरुवासरपर्यन्तं 4.09 इति लक्षं जनाः सन्त्रस्ताः। करिंगंज एकस्मिन् मण्डले एव 2.40 लक्षाधिकाः वृष्ट्या प्रवाहेण च बाधिताः वर्तन्ते। कोपिली बराक नद्यो अपायः कोपिली बराक नद्यो अपायस्तरं तीर्त्वा प्रवहन्त्यो वर्तेते। शताधिक शिबिरेषु 15,000 आश्रयं प्राप्नुवन्। 25,100 परिहार केन्द्राणि कार्याचरणे वर्तन्ते। प्रिय श्रोतारः, कर्नाटक राज्यस्य 24,200 वर्षस्य खार्द्री शामणपत्रिकाकार प्रशस्तिः प्रजावाणी पत्रिकायाः डेप्यूटी एडिटर एम नागराज वर्याय प्रदत्तास्ति। खार्द्री सम्मान स्मारक ट्रस्ट नामक संस्थया आयोजिते प्रशस्ति प्रदान समारंभे बीबीएपी अधिकारी HR उमाशंकर, ट्रस्ट मुख्य HR श्रीसा श्रीमती स्मिता अच्युतन आसन। श्रोतारा अग्रे सरम मातृधर्मं प्रत्यागमनं सुब्रह्मण्यम विश्व हिंदू परिषदो धर्म प्रसार विभागेन पंचग्रामस्य श्री पंचलिंगेश्वरालये शनिवासरे धर्मरक्षायागः प्राचलत्। तत्र क्रैस्तधर्मं प्रति मतान्तरं प्राप्तवतः 7 कुटुम्बानां 15 पुरुषान् 7 महिला च मातृधर्मं प्रति प्रत्यानयनं कृतम्। मातृधर्मं प्रत्यागतेभ्यः वस्त्राणि, धान्यानि, गृहोपयोगिनी वस्तूनि, देवचित्राणि च प्रदत्तानि। 7,000 गवां रक्षणं। भोपाल मध्य प्रदेशे सुष्ठुरूपेण गोहत्या निषेध नियमः परिपालित इति एतावत् पर्यन्तं 7,000 गवां रक्षणं कृतम्। एकमासे एव 50,500 प्रकरणानि पञ्जीकृतानि इति मध्य प्रदेशस्य मुख्यमंत्री मोहन यादव सूचयत्। कार्यक्रमे एकस्मिन् भाषमाणः राज्ये गोहत्या निषेध नियमः
सम्यक् रूपेण कार्यपथे वर्तते ते आराध्यं गवां चौर्य प्रेषणं विरुद्ध्य व्रजाग्रा स्वीकृता भागरूपेण 7,000 गावः रक्षिताः सर्वमण्डलेषु क्रम स्वीकरणाय आदेशः कृत इति असूतयत्रुताराग्रे सरामः वंशीलाल स्नुषा भाजपक्षे नवदेरे ४४ वर्षाणां कांग्रेस पक्षस्य सहवासाय विदायम् उक्तवती हरियाणा प्रान्तस्य पूर्व सचिवा किरण चौधरी बुधवासरे स्वपुत्र्या स्मृत्या सह भाजपक्षं प्राविशत् पञ्चवारं शासिका भूता इयं किरण चौधरी पूर्वमुख्यमन्त्रिणो दिवंशिलालस्य स्नुषा सद्य काले किरण चौधरी तोषम क्षेत्रे शासिका चेत् तस्याः पुत्री श्रुते भवानी महेन्द्रगडयोः प्राक्तन सांसदा वर्तते कांग्रेस पक्षाय त्यागपत्रस्य प्रदाने किरण हरियाण कांग्रेस संघटकं पूर्वतन मुख्यमंत्री भूपिन्दर वैयक्तिक स्वत्वम् इव कृतवान् अस्ति इति आरोपयत् 3,000 धावनैः इतिहास निर्माणं जार्ज सौंड धावनयन्त्रं कोहली विराट विश्वचषक क्रिकेट स्पर्धायां विश्वचषक क्रिकेट स्पर्धायाम् अन्यम् इतिहासम् अनिर्मातेषः T20 एकदिन विश्वचषकं च संयोज्य 3,000 धावनानि पूर्णम् अकरोत् एतत् साधनं कृतवान् अद्य यस्पिताडक विश्वे कीर्तिम् अभजत शनिवासरे बांग्लादेशं विरुद्ध्य अत्युत्तम अष्टम स्पर्धायां 37 धावनानि कृत्वा बाह्यो अभवत् एतेन T20 विश्वचषक स्पर्धायाः धावनानि 12 पर्यन्तम् अवर्धयत् विराट एकदिनात्मके विश्वचषके 95 धावनानि समग्रहणात् एवं आहत्य 3,002 धावनानि समग्रहणात् T20 विश्वचषके कोहली गरिष्ठं धावनं कृतवान् रोहित शर्मा 1,062 धावनैः द्वितीयस्थाने वर्तते एकदिनात्मके विश्वचषके सचिन तेंदुलकर 2,278 धावन संग्रहणं कृत्वा गरिष्ठरूपेण धावन कृतवतां यष्टिताडकानां पट्टिकायाम् अग्रस्थाने वर्तते विराट द्वितीय स्थाने वर्तते प्रियश्रोतारः अग्रे सरामः श्री सुधामंगलम सुसंपन्नम मैसूरु देव कृपया विश्वगुरु श्री व्यासराज तीर्थ गुरुणाम अनुग्रहेण महत्वपूर्वं श्री सुधामंगलम मैसूरु नगरे सवैभवं संपन्नम सुधामंगल महोत्सवः सप्ताहं यावत् भूत्वा मैसूरु महानगरे नूतनाध्यायस्य प्रारम्भाय साक्षी अभवत् इति सोसले श्री व्यासराज मठस्य श्री विद्याश्री श्री चरणाः सूचयन् कृष्णमूर्तिपुरं श्री व्यासराज मठे श्री सुधामंगलस्य अवलोकनं कृतज्ञता समर्पणे श्री चरणाः सर्वान् कार्यकर्तॄन् दानिनः समारम्भस्य यशसे सहकृतवन्तः इति अभ्यनन्दन् मंगल कार्यक्रमे 25 मठाधिपतयः शताधिकाः सुधाति विद्वांसः तमिलनाडु आंध्र प्रदेश कर्णाटकेभ्यः समागताः सहस्राधिकाः भक्ताः मैसूरु नगरे नूतनेतिहासं निर्ममिरे श्री व्यासतीर्थ विद्यापीठस्य 4 युवकाः श्री सुधाध्ययनं कृत्वा परीक्षां प्रदाय सुधा पंडिताः अभवन् प्रिय श्रोतार अग्रे सरामः मिथ्या वेदना तिरस्कृता प्रयागराज नीट परीक्षा लेखन समय मया उत्तरं लिखितं सूच्यंक पत्रम OMR छिन्नमिति न्यूनांकाः मया प्राप्ताः अतः पुनश्च परीक्षां लेखितुम् अवकाशः प्रदातव्यः इति उत्तर प्रदेशस्य आयुषी पटेल अलाहाबाद उच्च न्यायालयम् आवेदनं समर्पितवती आसीत् ताम् आवेदनम् उच्च न्यायालयः तिरस्करोत् सद्यः काले आयुषी सामाजिकान्तर्जाले छिन्नस्य OMR पत्रं प्रदर्श्य मम अन्यायो अभवत् मया 715 अंकाः प्राप्तव्या आसन् परम् OMR पत्रं छिन्नम् इति 25%
अंकाः प्राप्ताः इति न्यायालयं शरणम् आगच्छ। नीट परीक्षायाः व्यवस्थाकर्त्री NTA न्यायालय आयुपि इत्यभिधानाय इति अभिधानायाः अस्याः OMR पत्रं सुस्थितो वर्तते इति प्रादर्शयत्। अतः अस्याः आरोपः मिथ्या इति मत्वा उच्चन्यायालयः एतस्याः आवेदनं तिरस्करोत्। प्रिय श्रोतारः, अद्यतनीयाः वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मंगलम भवतु। जयतु संस्कृतम, जयतु भारतम। साथियों, पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे और उन तमाम संस्कृतानुरागियों तक आप पहुंचाएंगे जो भी शुभेच्छु हैं, जो भी श्रोतृगण हैं, जो प्रतिदिन संस्कृत में वार्ता सुनना पसंद करते हैं। कृपया आप उन तमाम मित्रों तक इसे पहुंचाने का कष्ट करेंगे। आज के लिए इतना ही। नमः संस्कृताय।